प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्त उपास्महे। वागीशाच्या सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युः तन्नमामि गजाननं। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदा अस्माकं सन्निधिं सन्निधिं क्रियात्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो मुनिभ्यो गुरुभ्यः। ఈ రోజున ఏచోయవాయావహ అనే సూత్రం చెప్పుకోవాలి. ఇంతకుముందు దాంట్లో ద్విత్వానికి సంబంధించినటువంటి సూత్రాలు వెళ్ళాయి. అనచిచ అనేది ద్విత్వం ఒకటి, తర్వాత వరుసకు ద్విత్వము రావటం ద్విత్వ నిషేధం. ఆ సూత్రాలు నాదిన్యాక్రోశే పుత్రస్య సర్వత్రిపుత్రిప్రభృతిషు శాకటాయనస్య సర్వత్ర శాకల్యస్య దీర్ఘాదాచార్యాణం అచోరహాభ్యాం ద్వే హలోయమాం యమిలోపః. ఇవన్నీ ద్విత్వానికి సంబంధించినవి అన్నమాట. మనం అట్లా గుర్తుపెట్టుకోవాలి. దీంట్లో ముఖ్యంగా మనకి ఎక్కువగా వచ్చేటువంటిది అనచిచ అనేటువంటి సూత్రం ఒకటి, అచోరహాభ్యాం ద్వే ఒకటి. ఈ రెండు ద్విత్వానికి ఎక్కువ చోట్ల వచ్చే అవకాశం ఉంటుంది. తర్వాత ద్విత్వం వచ్చినప్పుడు లోపము హలోయమామ్యమి లోపః అనేది ఒకటి లోపమానికి, అలాగే జరోజరి సవర్ణే అనేటువంటిది ఒకటి లోపం వస్తుంది సూత్రము. ఆ రెండు లోప సూత్రాలు అన్నమాట. సరే, ఇప్పుడు ఏచో అయవాయావహ, ఏషః అయవాయావహ ఇది పదచ్ఛేదః. ఏచః ఏవోంగ్ I ఔచ్, ఏవోంగ్ ఇత్యతః ఏకారాత్ ప్రభృతి ఐఔచ్ ఇత్యత్ర చకార పర్యంతం ఏచ్ ఇది ప్రత్యాహారः. ఏచ్ ప్రత్యాహారే ఏ ఓ I ఔ ఇది చత్వారः వర్ణాः సంతి. ఏచః అయవాయావహ అయ్ అవ్ ఆయ్ ఆవ్ అయవాయావహ ద్వంద్వ సమాసః. అయ్ ఆయ్ అయ్ అవ్ ఆయ్ ఆవ్ అయ్ అవ్ ఆయ్ ఆవ్. తత్ర యకారాంతౌ ద్వౌ వకారాంతౌ ద్వౌ అయ్ ఆయ్ ఏతౌ ద్వౌ యకారాంతౌ అవ్ ఆవ్ ఏతౌ వకారాంతౌ. యాంతాదేశః వాంతాదేశః ఇత్యపి వ్యవహరంతి. యాంతాదేశः నామ I अथवा आय् इति आदेशः, वान्तादेशः नाम अव् अथवा आव् इति आदेशः। तत्र क्रमात् अन्वयः यथा संख्यमनुदेशः समानाम् इति सूत्रं वर्तते। समानाम् अनुदेशः यथासङ्ख्यं भवति। समानानाम् समानानां समानाम् इत्युक्ते अर्थः कः इति चेत् उद्देश्य विधेययोः समसङ्ख्याकत्वे, उद्देश्य विधेययोः समसङ्ख्याकत्वे यथासङ्ख्यम् अन्वयः कर्तव्यः। नाम इतः पूर्वं मया उक्तं साधारणतया प्रतिसूत्रम् उद्देश्यं विधेयं निमित्तम् एतानि त्रीणि भवन्ति। तत्र उद्देश्यविधेययोः यथासङ्ख्येन अन्वयः भवति। अत्र एचः उद्दिश्य अयवायावान् विधत्ते, एचः ए ओ ऐ औ इति चत्वारः वर्णाः, तेषाम् ऐ औ आय् आव् इति चत्वारः आदेशाः। अतः अत्र यथासङ्ख्यं क्रमेण अन्वयः ए ओ ऐ औ ऐ औ आय् आव्। क्रमान्वये किं भवति? ए एकारस्य ऐ, ओ ओकारस्य औ, ऐ ऐकारस्य आय्, औ औकारस्य आव्, एवं रीत्या आदेशाः भवन्ति। एषः क्रमात् ऐ औ आय् आव् एते स्युः। कदा? अचि परतः, अचि परे नाम अचि इति सप्तम्यन्तम्। इतः पूर्वमेव उक्तं तस्मिन्निति निर्दिष्टे पूर्वस्य इति। सप्तमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्। अतः अचीति सप्तम्यन्तम् अजव्यवहितपूर्वस्य एचः स्थाने क्रमात् ऐ औ आय् आव् एते आदेशाः स्युः। अजव्यवहितपूर्वस्य एकारस्य स्थाने ऐ भवति, अजव्यवहितपूर्वस्य ओकारस्य स्थाने औ भवति, अजव्यवहितपूर्वस्य ऐकारस्य स्थाने आय् भवति, अजव्यवहितपूर्वस्य औकारस्य स्थाने आव् भवति। तत्र सूक्ष्मतया परिशीलनं कुर्वन्तु। ए ओ ऐ औ येषां सन्ध्यक्षराणि इति नाम वर्तते। नाम वर्णद्वयसंयोगेन एतानि अक्षराणि सम्पन्नानि। ए आ प्लस् इ ए, एवम् आ प्लस् उ ओ, अनन्तरम् आ प्लस् ए ऐकारः, आ प्लस् ओ औकारः। तत्र आ प्लस् इ ए, एदैतोः कण्ठतालु, तत्र स्थानानि उक्तानि, वर्णानां स्थानानि। एकारस्य ऐकारस्य च कण्ठतालु स्थानं कथं सम्पन्नं तत् इति चेत् तत्र अकारः कण्ठ्यः, इकारः तालव्यः। अकार इकारयोः संयोगे एकारः भवति, अतः एकारस्य कण्ठतालु स्थानम्। अकारः अकुहविसर्जनीयानां कण्ठः, अतः अकारः कण्ठ्यः। इचुयशानां तालु, इकारः तालव्यः। अकार इकारयोः संयोगे एकारः भवति। अतः अत्र पश्यन्तु, एकारस्य स्थाने ऐ इति आदेशः। एकारः कण्ठतालव्यः, तस्य स्थाने ऐ। ऐ इत्यत्र अकारः कण्ठ्यः, यकारः तालव्यः। इचु यशानां तालु, इकारस्य यकारस्य च तालव्यमेव, तालु एव स्थानं, नाम यकारः तालव्यः। तत्र स्थानसाम्यं सम्यक् भवति। एकारः अकार इकारयोः संयोगे एकारः भवति। अकारः कण्ठ्यः, एकारः इकारः तालव्यः। अकार इकारयोः संयोगे एकारः, अतः एकारः कण्ठतालव्यः भवति। एवम् अत्र ऐ इति आदेशः अपि कण्ठतालव्यः एव भवति। अकारः कण्ठ्यः, यकारः तालव्यः। अत एव एकारस्थाने ऐ इति आदेशः भवति। एवम् ओकारः, ओकारः कथं निष्पन्नः? अकारः प्लस् उकारः ओकारः भवति। नाम अकार उकारयोः संयोगे ओकारः भवति। अकारः कण्ठ्यः, उकारः ओष्ठ्यः। उपूपद्मानयानाम् ओष्ठौ इति। अतः ओकारस्य कण्ठ ओष्ठ, कण्ठोष्ठं स्थानम्। अत्र आदेशः पश्यन्तु, आदेशः अव्। अव् इत्यत्र अकारः कण्ठ्यः, वकारः ओष्ठ्यः। तथा च किम् अभवत्? ओकारस्य स्थाने औ आदेशः भवति। तत्र ओकारः कण्ठ ओष्ठ्य, कण्ठोष्ठ्यः। एवम् अत्र औ इति आदेशः अपि, तत्र अकारः कण्ठ्यः, वकारः ओष्ठ्यः। एवं तत्र साम्यं वर्तते। अतः ओकारस्य स्थाने औ इति आदेशः भवति। अनन्तरम् ऐ, ऐ इत्यस्य आय् इत्यादेशः। तत्र अकार एकारयोः संयोगे ऐकारः। तत्र अकारः कण्ठ्यः, ऐकार एकारः कण्ठतालव्यः। एवमत्र आदेशे आकारः कण्ठ्यः, यकारः तालव्यः। अतः स्थानसाम्यं वर्तते। अतः ऐकारस्य आय् इत्यादेशः। अनन्तरम् औ, औ इत्यस्य आव् इत्यादेशः। औकारः अकार ओकारयोः संयोगे औकारः। तत्र अकारः कण्ठ्यः, ओकारः कण्ठोष्ठ्यः। तथा च तत्र समुदाये औकारस्य एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं तत्र वर्तते। ओकार औकारयोः कण्ठोष्ठं स्थानम्। अत्र आदेशे आव् इति आदेशः। आकारः कण्ठ्यः, वकारः ओष्ठ्यः। एवञ्च स्थानि आदेशयोः तत्र स्थानसाम्यं दृश्यते। अत एव अत्र एकारस्य ऐ इति आदेशः, ओकारस्य औ इति आदेशः, ऐकारस्य आय् इत्यादेशः, औकारस्य आव् इत्यादेशः। तत्रापि किञ्चित् परिशीलनं कुर्मः इतोपि। तत्र ए। ओ एकारस्य गुणसंज्ञा वर्तते, ओकारस्य गुणसंज्ञा वर्तते। तत्र औ औ इत्यत्र अकारस्य गुणसंज्ञा वर्तते, ऐ ऐ इत्यत्र अकारस्य गुणसंज्ञा वर्तते। अनन्तरम् ऐ औ ऐकार औकारयोः वृद्धिसंज्ञा वर्तते। अत्र आदेशयोः आय् आय् इत्यत्र आकारस्य वृद्धिसंज्ञा वर्तते, आव् इत्यत्र आकारस्य वृद्धिसंज्ञा वर्तते। अतः तत्र साम्यम् एकारस्थाने ऐ एव भवति, ओकारस्थाने औ एव भवति, ऐकारस्थाने आय् एव भवति, औकारस्थाने आव् एव भवति। अतः क्रमात् इत्यनेन सुलभतया ज्ञायते। एचः नाम ए ओ ऐ औ, एतेषां क्रमात् ऐ औ आय् आव् एते स्युः अचिपरे। तत्र उदाहरणं हरे ए इति उदाहरणं, हरये इति रूपं भवति। हरये इति हरिशब्दस्य चतुर्थी एकवचनं रूपं, हरिशब्दस्य चतुर्थी एकवचनं। तत्र हरि इति प्रातिपदिकं, तस्मात् चतुर्थी एकवचने ए इति प्रत्ययः भवति। सु औजस् अम् औत्स्यस् टाभ्यां भिस् ङे भ्यां भ्यस् ङे चतुर्थी एकवचनं ङे प्रत्ययः, तत्र ङकारः इत्संज्ञकः, अतः एकारः शिष्यते। अतः हरिशब्दात् चतुर्थी एकवचनं ए इति प्रत्ययः। अनन्तरं तत्र शब्दाधिकारप्रक्रिया वर्तते। हरि इत्यस्य इकारस्य गुणः वर्तते, तदिदानीम् अनावश्यकं। गुणे इकारस्य गुणे एकारः। हरे ए, हरे इत्यत्र एकारः वर्तते, तस्य ए इति अच् परकत्वं वर्तते। अतः अजव्यवहितपूर्वस्य नाम अत्र परत्वेन स्थितः अच् एकारः, एकारस्य अव्यवहितत्वेन पूर्वं हरे इत्यत्र एकारः वर्तते। अतः अजव्यवहितपूर्वस्य एकारस्य स्थाने ऐ इति आदेशः भवति, ऐ इति आदेशः भवति। तदानीं किं भवति? हरय ए, हरे ए, एकारस्य ऐ आदेशे हरय ए। इदानीम् ऐ इतः पूर्वं हलञ्चम् इति संज्ञाप्रकरणे हलञ्चम् इति सूत्रमुक्तम्। उपदेशे अन्त्यं हल् इति स्यात्। उपदेशे नाम पाणिन्यमहर्षिणा अथवा कात्यायनेन वा प्रथमोच्चारणं यत् कृतम् आद्योच्चारणं स एव उपदेशः। उपदेशे अन्त्यम् हल् इति स्यात् इत्युक्तं तत्र। इदानीम् अत्र ऐ औ आय् आव् एते आदेशाः चत्वारः उपदेशाः भवन्ति। आदेशाः चत्वारः ऐ औ आय् आव् इति एते चत्वारः उपदेशाः भवन्ति। अतः उपदेशे अन्त्यं हल् इति स्यात्, हलन्त्यम् इति सूत्रेण अत्र अन्ते विद्यमान यकार वकाराणाम् इत्संज्ञा भवति। तत्र ऐ इत्यत्र यकारः वर्तते, औ इत्यत्र वकारः, आ इत्यत्र यकारः, आव् इत्यत्र वकारः वर्तते। उपदेशे अन्त्यम् अलित् स्यात् इत्युक्तत्वात् यकारवकारयोः इत्संज्ञा प्राप्ता। यदि इत्संज्ञा अस्ति चेत् किं भवति? तस्य लोपः इति सूत्रं। तस्य इतः लोपः स्यात्। तस्य नाम इत्संज्ञकस्य। अलन्त्यमिति सूत्रेण अथवा उपदेशे अजनुनासिक इत् इति सूत्रेण वा यस्य कस्यापि इत्संज्ञा अस्ति चेत् तादृशवर्णस्य इत्संज्ञकस्य लोपः स्यात् इति तस्य लोपः इति सूत्रस्य अर्थः। तस्य इति तच्छब्देन इत् इति शब्दः स्वीक्रियते। अतः तस्य नाम इतः इत्संज्ञकवर्णस्य लोपः स्यात्। लोपः नाम अदर्शनं लोपः इत्युक्तं संज्ञाप्रकरणे। प्रसक्तस्य अदर्शनं लोपसंज्ञौ स्यात्। अतः लोपः नाम तत्र यः वर्णः उच्चारणीयः वर्तते तस्य अदर्शनमेव लोपः। अतः अत्र अय्, अव्, आय्, आव् इत्यत्र आदेशानाम् अन्ते यकारः वकारश्च दृश्यते। तयोः इत्संज्ञा वर्तते। यदा इत्संज्ञा अस्ति तदा तस्य लोपः इत्यनेन लोपः भवति। अतः अनेन सूत्रेण इति यवयोर्लोपो न इति वदति। अनेन सूत्रेण लोपः प्राप्तः। वस्तुतः अत्र अय्, अव्, आय्, आव् इति आदेशेषु अन्ते विद्यमानयोः यकारवकारयोः तस्य लोपः इति सूत्रेण लोपः प्राप्तः। कुतः? हलन्त्यमिति सूत्रेण अत्र यकारवकारयोः इत्संज्ञा अस्ति। यदि इत्संज्ञा अस्ति तर्हि तस्य लोपः इत्यनेन लोपः भवति। परन्तु किं वदति? अत्र इत्संज्ञा यद्यपि अस्ति तथापि लोपः न भवति इति। कुतः लोपः न भवति इति चेत् तत्र कारणं वदति, उच्चारणसामर्थ्यात्। उच्चारणसामर्थ्यं नाम यकारवकारयोः उच्चारणसामर्थ्यात् नाम उच्चारणबलात् सामर्थ्यं नाम। कुत इति चेत् यदि लोपः स्यात् तर्हि तेषाम् उच्चारणमेव अनावश्यकं स्यात्। तत्र केवलम् अकार आकारयोः विधानमेव पर्याप्तं भवति। ऐ इति विधानं कृत्वा तत्र यदि यकारः लुप्यते चेत् अकारः एव शिष्यते। एवम् आय् इति आदेशम् उक्त्वा तत्र यकारः लुप्यते इति उक्तं चेत् तत्र आकारः एव शिष्यते। अतः यत् लाघवं किं भवति? अकार आकाराणां विधानमेव लाघवं भवति। ऐ, औ, आय्, आव् इति आदेशानां विधानं गौरवं भवति। गौरवं नाम भारं भवति इत्यर्थः। व्याकरणशास्त्रे अर्धमात्रालाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति काचन आचार्योक्तिः वर्तते, प्रसिद्धा उक्तिः। अर्धमात्रालाघवेन नाम सूत्ररचनाविषये अल्पाक्षरम् असन्दिग्धम् इत्युक्तम्। अतः यावच्छक्ति अल्पाक्षराणि भवेयुः सूत्ररचनायाम्। अतः यदि अर्धमात्रा न्यूनः भवति चेत् उच्चारणे लाघवं यदि स्यात्। तर्हि वैयाकरणाः पुत्रचरणे यावन्तम् उत्साहं प्राप्नुवन्ति, आनन्दं प्राप्नुवन्ति, तावन्तम् उत्साहम् उत्सवम् अत्र प्राप्नुवन्ति आनन्दं। केन? अर्धमात्रालाघवेन। नाम अत्र उद्देश्यं किम् इति चेत्, किमपि अनर्थकम्, एकमपि अनर्थकम् अक्षरं न भवति। पाणिनिसूत्रेषु एकमपि अनर्थकं वर्णं न भवति। अतः अत्र अकार आकारयोः विधानेनैव पर्याप्तं स्यात्, तर्हि यकार वकारयोः उच्चारणं व्यर्थं स्यात्। अतः उच्चारणसामर्थ्यात् अत्र यकारवकारयोः लोपः न भवति। तत्र उच्चारणसामर्थ्यं नाम अर्थः ज्ञातः इति मन्ये। एकवारम् आन्ध्रभाषायां वदामि। ఇక్కడ ఏ ఓ I ఔ వీటికి I అవ్ ఆయ్ ఆవ్ అనే ఆదేశాలు చెబుతున్నారు. హలంత్యం అనే సూత్రం చేత ఉపదేశములో చివర ఉన్న హల్లుకి ఇత్సంజ్ఞ వస్తుంది అని చెప్పడం చేత ఈ I అవ్ ఆయ్ ఆవ్ అనే ఆదేశాల్లో చివర ఉన్న హల్లుకి ఇత్సంజ్ఞ వస్తోంది. అలా ఇత్సంజ్ఞ వచ్చిన వాటికి తస్య లోప అనే సూత్రం చేత లోపం వస్తుంది. ఆ విధంగా ఇక్కడ I అవ్ ఆయ్ ఆవ్ అనే ఆదేశాల్లో చివరి వర్ణాలకి ఇత్సంజ్ఞ తర్వాత లోపము వచ్చేసినట్లయితే ఏం చెప్పినట్టు అవుతుంది అప్పుడు? ఆ ఆ అంతే, ఈ రెండే విధించినట్టు అవుతుంది. అక్కడ ఏకారానికి అయ్యు, ఓకారానికి అవ్వు విధించారు. యకారవకారాలు ఇత్సంజ్ఞ లోపముల చేత పోయినట్టయితే ఇంకా అకారం ఒకటే మిగులుతుంది. అంటే ఏకార ఓకారాలకి అకారము, అలాగే ఐకార ఔకారాలకి ఆయ్ ఆవు అని విధిస్తున్నాడు. అక్కడ కూడా యకార వకారాలు ఇత్సంజ్ఞ లోపముల చేత పోయినట్టయితే అక్కడ ఏమైనట్టు? ఆకారం ఒకటి విధించినట్టు అవుతుంది. అప్పుడు ఆకారము అకారము ఈ రెండే విధించినట్టు అవుతుంది. ఏవోలకి అకారము, అయ్యవులకి ఆకారము విధించినట్టు అవుతుంది. అటువంటిప్పుడు ఇంత శ్రమపడి అయ్యు అవ్వు ఆయ్ ఆవు అని చెప్పడం ఎందుకు? అయ్యవా యావా ఇంత మాట ఎందుకు? ఆ ఆ అనే రెండు వర్ణాలు వస్తాయని చెబితే సరిపోతుంది కదా. అంటే ఏమిటి? సులభంగానే చెప్పవలసి ఉండగా, లాఘవంగా చెప్పవలసి ఉండగా, అంటే ఆ ఆ అనే రెండింటినే చెప్పవలసి ఉండగా అయవాయావహ అని యకార వకారాలను ఉచ్చరించి చెప్పడం జరిగింది. అవి వ్యర్థంగా చెప్పినట్టయితే ప్రయోజనం లేదు. అంటే ఏ ప్రయోజనం లేకుండా చెప్పినట్టయితే గౌరవం అంటారు దాన్ని. గౌరవం అంటే బరువు. ఈ శాస్త్ర పరిభాషలో, మన లోక వ్యవహారంలో గౌరవం అంటే ఎవరినో మనం సత్కరించడానికి గౌరవం అంటూ ఉంటాం. ఆ అర్థం కాదు ఇక్కడ. గౌరవం అంటే బరువు అనమాట. లాఘవం అంటే తేలిక, సులువు. సులభంగా ఆ ఆ అని చెబితే సరిపోతుండగా అయ్యు అవ్వు ఆయు ఆవు అని ఇంత పెద్ద సూత్రం రాయటం ఎందుకయ్యా? అందుచేత ఏమంటున్నారంటే, యకార వకారాల్ని ఆయన అక్కడ ఉచ్చరించి విధిస్తున్నారు కాబట్టి వాటికి ఇతరత్ర ఇంకో ప్రయోజనం ఏమీ లేదు. అంటే యకార ఇత్సంజ్ఞగా ఉంటే ఫలానాది ప్రయోజనం, వకార ఇత్సంజ్ఞగా ఉంటే ఫలానా ప్రయోజనం అని ఇక్కడ వేరే ప్రయోజనం ఏమీ లేదు. ఇతరత్రా కూడా ఇత్సంజ్ఞక వర్ణాలు ఉంటాయి. వాటిని కూడా అక్కడ ఉచ్చరిస్తారు, ఉచ్చరించే చెబుతారు. కానీ ఆ ఇత్సంజ్ఞక వర్ణం వల్ల వేరే ప్రయోజనం ఉంటుంది. ఇక్కడ అటువంటి ప్రయోజనం ఏమీ లేదు. ప్రయోజనం లేకుండా యకార వకారాల్ని చెప్పి వాటికి ఇత్సంజ్ఞ లోపాలు చెప్పడం వల్ల ఉపయోగం ఏముంది? కాబట్టి యకార వకారాలు లోపించవు అన్నాడు. లోపించేటట్లయితే. ఆయన అ ఆ అని ఆ రెండు వర్ణాలనే విధిస్తే సరిపోను. అంటే ఏకార ఓకారాలకి అకారము, ఐకార ఔకారాలకి ఆకారము వస్తుందంటే సరిపోతుంది. ఇంత అయ్యి అవ్వు ఆయి ఆవు అని చెప్పాల్సిన పని ఉండేది కాదు. కాబట్టి ఏమంటున్నారు, ఉచ్చారణ సామర్థ్యం వల్ల, అంటే ఉచ్చారణ బలం వల్ల యకార వకారాలకి లోపము రాదు. ఇక లోపం రానప్పుడు ఇత్సంజ్ఞ కూడా ఉండదు. ఏవంచ ఇత్సంజ్ఞాపి ఇహ నభవతి. ఎందుకంటే ఇత్సంజ్ఞ ఎందుకు చెప్పారు? లోపమే, ఇత్సంజ్ఞ ఉన్నదానికి లోపం వస్తున్నాడు. లోపం రాబోయినప్పుడు దేనికోసమైతే ఇత్సంజ్ఞ చెప్పారో అది రానప్పుడు ఈ సంజ్ఞ మాత్రం ఎందుకు ఇంకా? కాబట్టి ఇక్కడ ఇత్సంజ్ఞ కూడా ఉండదు అన్నారు. చేత హరే ఏ అని ఉండగా హరే ఏ, ఏ అనేది చతుర్థి ఏకవచనం. హరిశబ్దం మీద చతుర్థి ఏకవచనం చేసినప్పుడు హరి ఏ అని ఉన్నప్పుడు హరిలో ఇకారానికి అక్కడ గుణం వస్తుంది. గుణం రావడం చేత హరే ఏ అవుతుంది. ఆ గుణసూత్రాలు అవి వేరు. శబ్దాధికారంలో గుణాలు అట్లాంటి వృద్ధులు అవన్నీ వేరు చెప్పబడతాయి. అందుచేత కేవలము ఇకారానికి గుణం వచ్చి ఏకారం వస్తుంది అని మాత్రమే తెలుసుకోండి. హరే ఏ అని ఉంటుంది. ఉండగా ఏకారానికి అచ్చుపరంగా ఉంది కాబట్టి ఈ సూత్రం చేత I అనే ఆదేశం వచ్చింది. వస్తే హరయ్ ఏ హరయే అవుతుంది. అలాగే విష్ణవే, విష్ణు శబ్దం, దీనికి చతుర్థి ఏకవచనం ఓ, విష్ణు ఓ. ఇక్కడ కూడా విష్ణువులో ఉకారానికి గుణం ఓకారం వస్తుంది. వస్తే విష్ణో ఏ. ఈ ఓకారానికి అచ్చుపరంగా ఉంది కాబట్టి ఓకార స్థానంలో అవ్ అనే ఆదేశం వచ్చింది. విష్ణవ్ ఏ, విష్ణవే అని. తర్వాత నాయక, ఇంకొకటి పావక అనేవి. నాయక ఇక్కడ నీ ప్రాపణే అనే ధాతువు, నీ ప్రాపణే ధాతువు, దాని మీద కృదంతము అని వేరే ప్రకరణం మనకున్నది. అక్కడ నువుల్ తృచౌ, నువుల్ తృచౌ అంటే ధాతోః కర్తరి నుల్ తృచ్ ఇతి ఏతౌ ప్రత్యయౌ స్తః. నీ ఇత్యస్మాత్ ధాతోః కర్తరి అర్థే ణువుల్ ప్రత్యయः. ణువుల్, ణువుల్ ఇత్యత్ర ణకారः ఇత్సంజ్ఞకः. వు ఇతి శిష్యతే. ఉకారస్య యువోరనాకౌ ఇతి సూత్రేణ వు ఇత్యస్య స్థానే అక ఇతి ఆదేశः భవతి. एवञ्च नी अक णुवुल् इत्यत्र नकारः इत्संज्ञकः, अतः णित् भवति। नकारः इत्संज्ञकः अस्ति इति कृत्वा सः प्रत्ययः णित् भवति। णिति प्रत्यये भरे अजन्तस्य धातोः वृद्धिः भवति। अचो इणिति इति सूत्रं वर्तते। अजन्तस्य इति णिति च प्रत्यये परे वृद्धिः भवति। अतः अत्र नी तत्र ईकारः अच्, अतः अजन्तः नी इति। तत्र ईकारस्य वृद्धिः ऐकारः भवति। नै अकः इति भवति। अत्र नै इति अकारः, तस्य अकः इत्यत्र अकारः अच्, अचुपरकत्वेन नै इति ऐकारः, ऐकारस्थाने एचोयवायावः अनेन सूत्रेण आय् इति आदेशः भवति। नाय् अकः नायकः इति रूपम्। वस्तुतः एवं नय्यकः नायकः इति वदामः, परन्तु शास्त्रीयतया तथा वक्तुं न शक्यते। कुत इति चेत् आदौ नी धातुः, नी धातोः। नुल् तृचौ इत्यनेन नुल् प्रत्ययः। नी वु, वु इत्यस्य युवोरणाकौ, युवोरणाकौ इति अकादेशः। नी अक, अनन्तरम् अचो इणिति इति सूत्रेण ईकारस्य वृद्धिः। नै अक, अनन्तरम् एचोयवायवः इति अनेन सूत्रेण आय् आदेशः। नाय् अक नायक, नायक इत्यस्मात् प्रथमाविभक्ति एकवचने सुप्रत्ययः। नायक सु, सुप्रत्ययस्य स्थाने रेफः, तस्य स्थाने विसर्गः भवति, नायकः इति रूपं भवति। नाम तत्र प्रक्रियाक्रमः तथा भवति। परन्तु सन्धिप्रकरणे वयं केवलं सन्धिपरिज्ञानार्थम् एवं वदामः, नै अकः नायकः इति। वस्तुतः अकः इति न भवति, अक इत्येव भवति। नै अक, ऐकारस्य स्थाने आय् आदेशः, नाय् अक नायक, अनन्तरं सुप्रत्ययः नायकः इति रूपम्। अनन्तरं पावकः, अत्र पूङ् पवने इति धातुः। पवनं नाम पवित्रम् इति, वायोः पवनः इति नाम वर्तते, पवित्रं करोति इति अभिप्रायः। अत्रापि पुञ् धातोः ण्वुल् प्रत्ययः, उ इत्यस्य अकादेशः, ऊकारस्य वृद्धिः औकारः, पौ अक, औकारस्य आवादेशः, पाव् अका पावक, सुप्रत्यये पावकः एवं भवति। हरे ए, एकारस्य अयादेशे हरये, विष्णो ए, ओकारस्य अवादेशे विष्णवे, नै अक, ऐकारस्य आयादेशे नायकः, पौ अक, औकारस्य आवादेशे पावकः। हरये विष्णवे नायकः पावकः। अनन्तरं वान्तो इ प्रत्यये, वान्तः इ प्रत्यये। इतः पूर्वं एचो अयवायावः इत्यत्र मया उक्तम्। ऐ आय् एतौ द्वौ यान्तौ, यकारान्त आदेशौ। अव् आव् एतौ द्वौ वकारान्त आदेशौ। इदानीमत्र सूत्रे वान्तः इ प्रत्यये, इ इति सप्तम्यन्त्रम्, इय् इय् यकारमात्रम् इय्, तस्य सप्तमी विभक्तिः इ, प्रत्ययशब्दस्य सप्तमी विभक्तिः एकवचनं प्रत्यये। यत्र विशेषणं विशेष्यञ्च सप्तम्यन्तत्वेन वर्तते तत्र तदादि इति अर्थः वक्तव्यः। यस्मिन् विधिस्तदादावल्ग्रहणे इत्युक्तम्। यस्मिन् नाम यस्मिन् इति सप्तम्यन्तं रूपम्। अतः अल्ग्रहणम्, अल् नाम वर्णः, अलम् उच्चार्य नाम वर्णं स्वीकृत्य यदि सप्तम्यन्तत्वेन विशेषणं भवति चेत् तत्र अर्थः तदादि इति अर्थः वक्तव्यः। इतः पूर्वं विशेषणं येन विधिस्तदन्तस्य विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इत्युक्तं। तत्र विशेषणं सप्तम्यन्ते न भवति, पञ्चम्यन्तं वा षष्ठ्यन्तं वा भवति। तत्र तदन्तस्य इति वक्तव्यम्। यत्र विशेषणं सप्तम्यन्तं भवति विशेष्यमपि सप्तम्यन्ते एव भवति। अतः यत्र विशेषणं సప్తమ్యంతత్వేన ఉక్తం తత్ర తదాది ఇత్యర్థः వక్తవ్యः. अतः अत्र प्रत्यये इति सप्तम्यन्तं विशेष्यं, तस्य विशेषणं इ इति सप्तम्यन्तं विशेषणम्। अतः यत्र विशेषणं सप्तम्यन्तम् अपि च वर्णग्रहणम् इय्, अत्र यकारः एकः वर्णः स्वीकृतः। अतः वर्णग्रहणं कृत्वा यत्र विशेषणं सप्तम्यन्तत्वेन वर्तते तत्र अर्थः तदादिः इत्यर्थः वक्तव्यः। अतः इ प्रत्यये यकारादौ प्रत्यये, प्रत्यये इति सप्तम्यन्तं, तदादि इति वक्तव्यं खलु। अतः यकारादि प्रत्यये सप्तम्यन्तम्, अत्रापि विशेषणमपि सप्तम्यन्ते स्यात्। अतः यकारादौ, आदिशब्दस्य सप्तमी एकवचनम् आदौ, यकारादौ प्रत्यये परे इ प्रत्यये इत्यस्य अर्थः कः? यकारादौ प्रत्यये परे। इतः पूर्वमेव उक्तं तस्मिन् इति निर्दिष्टे पूर्वस्य सप्तम्यन्तम् उक्तं चेत् अव्यवहितेन पूर्वस्य इत्यर्थम्। अतः यकारादिप्रत्यय अव्यवहितत्वेन पूर्वं विद्यमानस्य वान्तः आदेशः भवति, वकारान्तः आदेशः भवति। विद्यमानस्य कस्य? इतः पूर्वमेव उक्तम् एचः यकारादिप्रत्यय अव्यवहितत्वेन पूर्वं विद्यमानस्य एचः वान्तादेशः भवति। अत्र आदेशदृष्ट्या स्थानिद्वयं स्वीक्रियते। कुत इति चेत् वान्तादेशः इत्युक्तं वान्तः, तत्र पूर्वसूत्रे वकारान्त आदेशौ द्वौ स्तः, अव् आव्। तत्र तयोः स्थानिनौ अपि निर्दिष्टौ। एचोयवायवः इति सूत्रे एचः इति चत्वारः वर्णाः, तेषां क्रमशः ऐ औ आय् आव् इति आदेशाः उक्ताः। अतः तत्र वान्तादेशौ द्वौ स्तः, तयोः स्थानिनौ अपि द्वौ स्तः, ओकारस्य औ, औकारस्य आव्। अतः अत्र कथं वा स्वीकर्तव्यम् इति चेत् वान्तशब्देन अव् आव् इति आदेशद्वयं स्वीक्रियते। ऐ आय् इति यकारान्त आदेशौ, अतः तौ न स्वीक्रियेते, केवलम् अव् आव् इति आदेशद्वयं स्वीक्रियते। तयोः स्थानिनौ कौ इति चेत् वान्तादेशस्य అంటే अव्विच्यस्य स्थानी ओकारः, आव्विच्यस्य स्थानी औकारः। अतः एचः इति चत्वारः वर्णाः यद्यपि सन्ति तथापि वान्तादेशयोग्यौ ओकार औकारौ एव अत्र स्वीक्रियेते। कुतः साम्यम् आवश्यकं खलु, स्थानसाम्यम्। अतः अवादेशः आवादेशः, अत्र आदेशद्वयम्, एतद्वयस्य तत्र योग्यं स्थानी किम् इति चेत् तत्र ओकारः औकारश्च तत्र स्थानिद्वयम्। अव्वित्यादेशस्य योग्यं स्थानी, योग्यः स्थानी ओकारः, आव् इति आदेशस्य योग्यः स्थानी औकारः। अतः एचः इति यद्यपि चत्वारः वर्णाः सन्ति तथापि तेषां योग्यत्वेन स्थानियोग्यत्वेन वान्तादेशयोग्यत्वेन ओकार औकारौ एव स्वीक्रियेते। अतः यकारादौ प्रत्यये परे ओदौतोः, ओकारः औकारः, ओदौतोः नाम ओकारस्य औकारस्य च औ आव् एतौ स्तः। ओकारस्य औ इति आदेशः, औकारस्य आव् इति आदेशः। तत्र स्थान्यादेशभावः पूर्वसूत्रे एव निर्णीतः। एकारस्य ऐ उभयोः स्थान्यादेशभावः, ओकारस्य औ एवम् ऐकारस्य आय्, औकारस्य आव्, एवं रीत्या तत्र येचाम् अयवायावानां च स्थान्यादेशभावः एचोयवायवः इति सूत्रे एव निर्णीतः अस्ति। अतः तदेव अत्र स्वीक्रियते। परन्तु अत्र आदेशः केवलं वान्तः एव आदेशः उक्तः। पूर्वसूत्रोक्त आदेशेषु वान्तादेशौ द्वौ स्तः, औ इति आव् इति। अतः तयोः आदेशयोः यौ स्थानिनौ तत्र निर्णीतौ तावेव अत्र स्वीक्रियेते। अतः ओकार औकारावेव अत्र स्वीक्रियेते। अतः ओकारस्य औ इत्यादेशः, औकारस्य आव् इत्यादेशः भवति। कदा? यकारादौ प्रत्यये परे। అర్థం తెలిసిందనుకుంటున్నాను. పై సూత్రంలో I అవ్ ఆయ్ ఆవ్ అనే నాలుగు ఆదేశాలకి ఏ ఓ I ఔ అనేటువంటి స్థానులు అక్కడ నిర్ణయింపబడి ఉన్నాయి. నిర్ణీతములు, కొత్తగా వెతుక్కోకలేదు. ఏచహ అయవాయావహ అని చెప్పాడు కాబట్టి, కాబట్టి స్థాన్యాదేశభావం అక్కడ నిర్ణీతమైపోయింది. కాబట్టి ఇక్కడ వాంతములు అంటే అవ్వు ఆవులు మాత్రమే వకారాంతాలు, అయ్యు ఆయులు యకారాంతాలు, అంటే అవి తీసుకోవడానికి లేదు. వాంతః అంటే అవ్వు ఆవు ఈ రెండే తీసుకోవాలి. కాబట్టి ఈ ఆదేశములకు యోగ్యములైన స్థానులు ఏవి అవుతాయి? అక్కడ ఓకార ఔకారములు ఉన్నాయి. అంచేత ఓకార ఔకారములకు అవ్వు ఆవు అనే ఆదేశములు వస్తాయి అనే అర్థం స్వీకరించాలన్నమాట. ఎప్పుడు? యకారాదౌ ప్రత్యయే పరే, యకారాది ప్రత్యయం పరంగా ఉండగా. గోర్వికారో గవ్యం గోపయసోర్యత్ ఇది యత్ ప్రత్యయః. గోశబ్దాత్ పయస్ శబ్దాత్ చ వికారార్థే యత్ ప్రత్యయः భవతి. అతः గో యా, యా इति యకారాది ప్రత్యయः. యకారాదౌ ప్రత్యయే పరే ఓకారస్య ఔ ఆదేశः. अतः गव्य इति भवति। ततः सुप्रत्यये गव्यं गोपयसोर्यत् इति यत् प्रत्ययः। नावातार्यं नाव्यं नव्वयो धर्म इत्यादिना यत्। तत्र नाव्यं नौ या, या इति यकारादि प्रत्ययः। यकारादौ प्रत्यये परे नौ इत्यत्र औकारस्य आव् इत्यादेशः। नाव्य तथा सुप्रत्यये नाव्यं। सुप्रत्यये पुंलिङ्गे विसर्गः दृश्यते, स्त्रीलिङ्गे सुप्रत्ययस्य लोपः भवति, नपुंसकलिङ्गे सुप्रत्ययस्थाने अं भवति। अतः अत्र गव्यं नाव्यम् इत्यत्र नपुंसकलिङ्गे प्रथमा एकवचनं सुप्रत्ययः एव, तस्य अमादेशत्वेन गव्यं नाव्यम् इति भवति। नायकः पूर्वं नायकः पावकः, तत्र पुंलिङ्गः, अतः सुप्रत्ययस्य रेफः अनन्तरं विसर्गः, अतः नायकः पावकः इति भवति। विकारार्थे यत् इति प्रत्ययः, गोर्विकारः गव्यम् इति भवति। पयसः विकारः भवति, पायसम् इति वदामः। नावातार्यं नाव्यं नौ, నావాతార్యం నౌక చేత దాటదగినది అని అర్థం. ఇదే ఈ నౌశబ్దమే మనకి తెలుగు భాషలో నావ అనే పదం ఏర్పడింది. ఇక్కడ నావా అంటే తెలుగు అనుకోకండి. నౌశబ్దానికి తృతీయ ఏకవచనం నావా అంటే నావ చేత అని తృతీయ. నావ చేత దాటదగినది, తార్యం అంటే దాటదగినది, నావ్యం అనవుతుంది. ఇక్కడ now yeah ఔకారస్య స్థానే ఆవాదేశే నావ్య సుప్రత్యయే నావ్యం. గోర్యూతౌ ఛందసి ఉపసంఖ్యానం. గోః యూతౌ, యూతి ఇతి శబ్దः. యూతౌ యూతి శబ్దే పరే గోః గోశబ్దస్య అవాదేశः భవతి. कुत्र ఛందసి వేదే భవతి. एवम् अध्वपरिमाणे च, अध्वा नाम मार्गः, अध्वपरिमाणः मार्गस्य परिमाणः। तदानीं गोशब्दस्य अवादेशः भवति यूतिशब्दे परे। गव्यूतिः, गव्यूतिशब्दस्य गव्यूतिस्त्री क्रोशयुगं, गव्यूतिशब्दस्य क्रोशयुगम् इत्यर्थः। क्रोशयुगं नाम क्रोशः नाम चत्वारः मैल्स् भवति क्रोशयुगम्, अतः 8 मैल्स् भवति गव्यूतिशब्दस्य अर्थः। गव्यूतिः इति स्त्रीलिङ्गे भवति। अमरकोशे उक्तं गव्यूतिस्त्री क्रोशयुगम् इति। तत्र अध्वनः परिमाणः अत्र स्वीक्रियते। वेदे अपि गव्यूतिशब्दः वर्तते। अध्वपरिमाणे लोके अपि प्रयोक्तुं शक्यते। गव्यूतिशब्दः वेदे अपि वर्तते। अतः गोः यूतौ छन्दसि नाम वेदे यूतौ यूतिशब्दे परे गोशब्दस्य अवादेशः भवति वेदभाषायाम् इत्युक्तम्। अनन्तरम् अध्वपरिमाणे वाच्ये गोशब्दस्य यूतिशब्दे परे अवादेशः भवति इत्यर्थः। ऊति यूति इत्यादिना यूतिशब्दो निपातितः। तत्र उणादिसूत्राणि इति कानिचन सूत्राणि शाकटायनेन विरचितानि सन्ति। तत्र केषाञ्चित् शब्दानां प्रक्रिया उक्ता। ये ये शब्दाः पाणिनिना परित्यक्ताः तेषां शब्दानां पुनः तेषामपि केषाञ्चन शब्दानामेव, सर्वेषां न, शब्दानां प्रक्रिया शाकटायनेन उक्ता। पाणिनिमहर्षिणा भाषायां पदविषये द्वौ सिद्धान्तौ स्तः। भाषायां विद्यमानानां पदानां समूहद्वयं वर्तते, व्युत्पन्नशब्दाः अव्युत्पन्नशब्दाः इति। अव्युत्पन्नशब्दाः नाम येषां शब्दानां प्रकृतिप्रचयविभागः नास्ति ते शब्दाः अव्युत्पन्नाः। येषां शब्दानां प्रकृतिप्रचयविभागः वक्तुं शक्यते ते शब्दाः व्युत्पन्नाः। अतः भाषायां व्युत्पन्नाः अव्युत्पन्नाश्च सन्ति इति पाणिनिमहर्षेः अभिप्रायः। शाकटायनस्य अभिप्रायस्तु सर्वे अपि शब्दाः వ్యుత్పన్నాః ఏవ ఇతి తస్య అభిప్రాయः. సర్వం ధాతుజమాః శకటస్య చ తోకం ఇతి యాస్కమహర్షిణా నిరుక్తగ్రంథే ఉక్తం. సర్వమపి శబ్దజాలం ధాతుజం నామ ధాతోః నిష్పన్నమేవ. అతः శాకటాయనస్య అభిప్రాయే సర్వేపి శబ్దాः వ్యుత్పన్నాः ఏవ భవంతి. పాణినిమహర్షేः అభిప్రాయే కేచన వ్యుత్పన్నాः కేచన అవ్యుత్పన్నాः अपि सन्ति इति पाणिनेः अभिप्रायः। अतः परन्तु पाणिनिमहर्षिः शाकटायनेन लिखितानि उणादिसूत्राणि अङ्गीचकार, तान्यपि स्वीकृतवान्, न तिरस्कृतवान्। शाकटायनस्य अभिप्रायं न तिरस्कृतवान्। अतः उणादयो बहुलम् इति कृत्प्रत्ययप्रकरणे एकं सूत्रं वर्तते, उणादयो बहुलम् इति। नाम शाकटायनमहर्षिणा यानि उणादिसूत्राणि उक्तानि तानि बहुलम् अत्र स्वीक्रियन्ते, नाम विकल्पेन स्वीक्रियन्ते, सर्वथा स्वीकरणीयमिति न, यदि इच्छा अस्ति तदपि स्वीकर्तुं शक्यते इति रीत्या तेषामपि अङ्गीकारं प्रकटितवान् पाणिनिमहर्षिः। अतः तादृशसूत्रेषु इदम् ऊति यूति इत्यादिना यूतिशब्दो निपातितः। एवं वान्त इच्छदवकारात् गोर्यूताविचित्रशकाराद्वा पूर्वभागे लोपो व्योः वलीति लोपेन वकारः प्रसृष्यते, तेन श्रूयमाणवकारान्तः आदेशः स्यात्, वकारो न लुप्यते इति यावत्। पुनः अत्र पश्यन्तु किं जातं। गव्यं गो यं या इति प्रत्ययः, गो या ओकारस्य अवादेशः, गौ य। एवं नावातार्यमित्यत्र नौ य औकारस्य आवादेशः, नाव् य। अत्र किमभवत् इति चेत् लोपस्याकल्यस्य इति सूत्रं वर्तते। लोपो व्योर् लोपस्याकल्यस्य न, लोपो व्योर्वली इति सूत्रं वर्तते। वलि वलादौ आर्धधातुके परे व्योः वकार यकारयोः लोपः भवति इति लोपो व्योर्वली इति सूत्रस्य अर्थः। लोपो व्योः वलि, वलि इतः पूर्वमुक्तं वलि इति सप्तम्यन्तम्, आर्धधातुके इति सप्तम्यन्तम्, अतः तदादि इत्यर्थः। अतः वलादौ आर्धधातुके परे वकारयकारयोर्लोपः स्यात् इति तस्य अर्थः। अत्र या इति प्रत्ययः वलादि आर्धधातुकः। या या इति प्रत्ययः न, अत्र लोपः तेन न भवति। लोपशाकल्यस्य इत्यनेन लोपः भवति। लोपशाकल्यस्य इत्यनेन अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः स्यात् अशिपरे। लोपः शाकल्यस्य इति सूत्रं लोपसूत्रं, लोपोर्व्योर् इति सूत्रमपि लोपसूत्रमेव, तत् किञ्चित् अनन्तरं वदामि। आदौ एतत् लोपशाकल्यस्य इत्यस्य अर्थः कः इति चेत् अवर्णपूर्वयोः यवयोः लोपः स्यात् अशिपरे इति तस्य अर्थः। लोपः शाकल्यस्य इत्यस्य अर्थः। अश् अश् नाम किं भवति? ऐ उण् इत्यत्र अकारात् जबगडदस् इत्येतत् पर्यन्तम् अश् प्रत्याहारः। अत्र गव् या इति वर्तते, गव्यमित्यत्र, अथवा नाव् या नाव्यमित्यत्र। तत्र या इति अश् भवति यकारः। ऐ उण् इत्यत्र अकारात् जबगडदश् इत्यत्र शकारपर्यन्तम् अश् भवति। अतः अत्र यकारः अश्। अश् परे पदान्तयोः यकारवकारयोः लोपः उक्तः, लोपस्याकल्यस्य सूत्रेण। अत्र गोः विकारं, गोः विकारः गव्यमित्यत्र गोः इत्युच्यते। अतः गो इति पदम्, ओकारस्य अवादेशे गव् इति पदं, वकारः पदान्ते विद्यमानः वकारः भवति। एवमेव नाव्यमित्यत्रापि नौ नावा इति तृतीयान्तं पदं, तत्र विभक्तिः लुप्यते, विभक्तिलोपे अपि तस्य पदत्वं वर्तते। अतः नौ इति पदम्, औकारस्य आवादेशे नाव् इति पदम्, अतः वकारः पदान्ते विद्यमानः वकारः भवति। लोपस्याकलस्य इति सूत्रं किं वदति? अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः स्यात् वा अशि परे इति वर्तते। अतः अत्र यकारः अश्, अश्परकत्वेन पदान्ते विद्यमानस्य यकारस्य गव् इत्यत्र वकारः, पदान्ते विद्यमानस्य वकारस्य गव् इत्यत्र वकारः वर्तते, नाव् इत्यत्र वकारः वर्तते। उभयत्रापि वकारस्य लोपः प्राप्नोति। लोपस्याकलस्य इत्यनेन नव्यं गव्यमित्यत्र नाव्यमित्यत्र च वकारस्य लोपः प्राप्नोति। अवर्णपूर्वयोः इत्युक्तं तत्र गौ इत्यत्र वकारात् पूर्वम् अकारः वर्तते, नाव् इत्यत्रापि वकारात् पूर्वम् आकारः, अवर्णः, अवर्णः नाम ह्रस्वः वा भवतु दीर्घः वा भवतु। अतः अवर्णपूर्वस्य वकारस्य पदान्ते विद्यमानस्य वकारस्य एवं यकारस्यापि, अत्र यकारः नास्ति वकारः अस्ति, अवर्णपूर्वस्य वकारस्य अशि परे यकारः अश्यु, अतः अशि परे लोपस्याकलस्य सूत्रेण लोपः अत्र प्राप्नोति। एवं तदानीं किमुक्तम्? अत्र यकारस्य लोपः न भवेत्। यदि लोपः स्यात् गव्यमिति नाव्यमिति रूपसिद्धिर्न भवति। अतः तत्र लोपः न भवति इति वदति। तत्र किञ्चित् उपायं वदति, लोपस्य अभावे उपायं किं करोति? वान्त इत्यत्र वकारात् गोर्यूतौ इत्यत्र चकारात् वा पूर्वभागे लोपो व्योहिति लोपेन वकारः प्रसृष्यते। वान्तः, वकारस्य पूर्वं वकारः, वान्तः इति अस्ति इति चिन्तयतु, वान्तः इत्यस्ति इति चिन्तयतु। एवं गोर्यूतौ छन्दस्सुपसङ्ख्यानम् इत्यत्र छन्दसि तत्र चकारात् पूर्वं वकारः छन्दसि इति अस्ति इति चिन्तयतु। वान्तः इत्यत्र वकारात् पूर्वम् अन्यः वकारः वान्तः, वान्तः। एवं गोर्यूतौ छन्दस्युपसङ्ख्यानम् इत्यत्र चकारात् पूर्वं वकारः छन्दसि, तर्हि न दृश्यते खलु, वकारः अस्ति इति चिन्तयतु, परन्तु तत्र न दृश्यते। कुतो न दृश्यते इति चेत् तस्य लोपः आगतः इत्युक्तवान्। केन सूत्रेण? लोपो व्योर्वलि इति सूत्रेण तस्य लोपः आगतः। लोपो व्योर्वलि इति सूत्रेण तस्य लोपः आगतः, वकारः प्रशिष्यते। किमभवत्? वान्तः इत्यत्र रकारः वल् भवति, वान्तः इत्यत्र वकारः वल्, वलिपरे लोपो व्योः वकारयकारयोर्लोपः स्यात्। अतः वकारः वल्, तस्मिन् परे पूर्वस्य वकारस्य लोपः आगतः, अतः तत्र वकारो न दृश्यते। एवमेव छन्दसि इत्यत्र छकारात् पूर्वं वकारः वर्तते, परन्तु तत्रापि छकारः वल् भवति, तस्मिन् परे वकारस्य लोपः आगतः, अतः तत्रापि वकारः न दृश्यते। नाम तत्र वस्तुतः वकारः वर्तते, स तु वकारः लोपोव्योर्वलि इति सूत्रेण लुप्तः, अतः न दृश्यते इत्युक्तवान्। तेन किं प्रयोजनम् इति चेत् वान्तः नाम वान्तः वकारान्तः एव वान्तः, वान्तः वान्तः इत्यनेन विशेषः अर्थः कः इति चेत् वकारान्तत्वेन विद्यमानः वान्तः एव आदेशः भवति। तात्पर्यं वकारस्य लोपः न भवति इति तात्पर्यम्। वान्त इत्यत्र वकारात् गोर्यूता इत्यत्र चकाराद्वा पूर्वभागे लोपो व्योर्वलि इति सूत्रेण इति लोपेन वकारः प्रसृष्यते। प्रश्लेषः नाम मध्ये क्षेपणं, नाम वस्तुतः तत्र न दृश्यते। कुतो न दृश्यते? व्योर्वलि इति सूत्रेण वकारः लुप्तः, अतः न दृश्यते। परन्तु तत्र वकारः वर्तते, तत्र वर्तते इत्यनेन किं प्रयोजनम् इति चेत् वान्तः वान्तः एव इति तात्पर्यम्। वान्तः वान्तः एव भवति, केवलम् एकवारं यदि उक्तं चेत् तर्हि अलं, पुनः वचनेन किं प्रयोजनं? दार्ढ्यं, दृढत्वेन सिद्ध्यर्थं द्वितीयवारम् उच्यते। लोकेपि अस्माभिः यदि अवश्यं कर्तव्यं चेत् वयं पुनः पुनः वदामः। तद्वदत्रापि वान्तः वान्तः इत्युक्तत्वात् वकारान्तः आदेशः वकारान्तत्वेनैव भवति इति तात्पर्यं। तेन किं प्रयोजनम् इति चेत् वकारस्य लोपः न भवति इति तात्पर्यं। तेन तथा प्रश्लेषकारणेन श्रूयमाणवकारान्त आदेशः स्यात्। श्रूयमाणवकारान्तः नाम प्रयोगे वकारस्य श्रवणं भवेत्, तादृश श्रूयमाणवकारान्तः आदेशः अत्र भवति। अर्थात् वकारो न लुप्यते इति यावत्। अतः अत्र वकारस्य लोपः न कर्तव्यः। यद्यपि लोपस्याकल्यस्य इति सूत्रेण विकल्पेन अत्र लोपः प्राप्तः, तथापि स लोपः अत्र न कर्तव्यः इति तात्पर्यम्। एवम् ఏతావతాలం ఒక్కసారి ఇది తెలుగులో చెప్తున్నాను వినండి. యకారాది ప్రత్యయం పరంగా ఉండగా వాంతాదేశం, ఏచ్చులకి వాంతాదేశం వస్తుంది అని. ఈ వకారాంత ఆదేశము వెనకాల ఏచోయవాయవహ సూత్రంలో రెండే వకారాంత ఆదేశాలు ఉన్నాయి, అవ్వు ఆవ్వు అనేవి. అక్కడ ఏచులు నాలుగు చెప్పారు, ఏవో అయ్యో, నాలుగిటికి నాలుగు ఆదేశాలు చెప్పారు. దాంట్లో వకారాంత ఆదేశం రావడానికి యోగ్యమైన ఏచ్చులు ఏవి అంటే ఓకార ఔకారాలు. అందుచేత ఏచ్చులకి వాంతాదేశం వస్తుంది అని చెప్పినా ఆ ఏచ్చులు ఏవి తీసుకోవాలి? ఇక్కడ ఓకార ఔకారములే తీసుకోవాలి. ఎందుకంటే వకారాంత ఆదేశం రావడానికి యోగ్యమైన స్థానులు అవే అవుతాయి కాబట్టి. స్థాన్యాదేశ భావము పూర్వసూత్రంలోనే నిర్ణయం చేయబడింది. కాబట్టి ఏకార ఐకారాలైతే అయ్యు ఆయ్ అనే ఆదేశాలు, ఓకార ఔకారాలకి అవ్వు ఆవు అనే ఆదేశాలు అక్కడ వస్తాయి అని చెప్పడం జరిగింది. అందుచేత వాంతాదేశములు అంటే అవ్వు ఆవులే కాబట్టి వాటికి యోగ్యమైన స్థానులు ఓ అవులే అవుతాయి. అంచేత ఇక్కడ అర్థంలో ఏం చేశారు? యకారాదౌ ప్రత్యయే పరే ఓదౌతోహో అవ్వు ఆవు ఏతౌ స్థహ అని చెప్పారు. యకారాది ప్రత్యయం పరంగా ఉండగా ఓకార ఔకారాలకి అవ్వు ఆవు అనే ఆదేశాలు వస్తాయి అని చెప్పాడు. సరే, అక్కడ గవ్యం అనే చోట గోశబ్దానికి యా చేశారు. గోశబ్దం మించి అవాదేశం చేస్తే గవ్వు యా గవ్యం అయింది. అలాగే నావ్యం అనే చోట నవ్వు యా ఔకారానికి ఆవాదేశం చేస్తే నావు యా నావ్య నావ్యం అనేది. ఇలా చేసేకి ఇక్కడ ఏం ఇబ్బంది వచ్చింది? లోపశాకల్యశ అనే సూత్రంలో ఏం చెబుతున్నారంటే అవర్ణపూర్వయో పదాంతయో యవయో లోపో వాస్యాత్ అసిపరే అని చెప్తున్నారు. అశ్యుపరంగా ఉండగా పదాంతమందున్న అకారము పూర్వమందున్న యకార వకారాలకి లోపం వస్తుంది. పదాంతమందున్న యకార వకారాలకి, ఆ యకార వకారాలకు పూర్వమందు అకారం ఉండాలి. అకారం అంటే హ్రస్వమైనా ఉండొచ్చు, దీర్ఘమైనా ఉండొచ్చు. ఇప్పుడు ఇక్కడ ఏమైంది? గోహ వికార తద్ధిత ప్రత్యయాలు చేసినప్పుడు ఏం చేస్తారంటే వీటిని తద్ధిత ప్రత్యయాలు అంటారు. ఈ వికారం అని కానీ, అపత్యం అని కానీ, సమూహం అని కానీ, ఇలా రకరకాల అర్థాల్లో చెప్పబడిన ప్రత్యయాలు ఉంటాయి. వాటిని తద్ధిత ప్రత్యయాలు అంటారు. ఆ తద్ధిత ప్రత్యయాలన్నీ కూడా సుబంతాల మీద వస్తాయి. ఇప్పుడు గోహు, గోవు యొక్క వికారము చేత గోహ అనే షష్యంతం మీద యా అనే ప్రత్యయం వచ్చింది. తద్ధిత ప్రత్యయం వచ్చిన తర్వాత ఏమవుతుందంటే ఆ షష్ఠీ ప్రత్యయం లోపించిపోతుంది. ప్రత్యయం లోపించినప్పటికీ దానికి ప్రత్యయం ఉన్నప్పుడు ఏ సంజ్ఞ అయితే ఉందో అదే సంజ్ఞ ఉంటుంది. అందువల్ల గోశబ్దం మీద షష్ఠీ విభక్తి చేస్తే గోహ అనేది పదం, సుప్తిగంతం పదం అని పద సంజ్ఞ ఉంటుంది. కాబట్టి ఇది పదం అవుతుంది అనమాట. పదము చివరిలో ఓకారానికి అవాదేశం వచ్చినప్పుడు పదాంతమందున వకారం అవుతుంది. ఈ వకారానికి వెనకాల అకారం ఉంది. అంచేత పదాంతమందుంది, అవర్ణపూర్వమైంది. దీనికి యకారం అశ్యుపరంగా ఉంది. అందుచేత లోపశాకల్యశ సూత్రం చేత యకారానికి లోపం వస్తుంది. అదేవిధంగా గవ్యూతి నావ్యం అక్కడ కూడా అంతే, ఆకారం ఉంది. ఇక్కడ కూడా now శబ్దం నావా అని తృతీయాంతమైన పదం, పదం కాబట్టి ఈ now పదము, నావ్ అనేది పదాంతమందున వకారం, నావ్ అనే చోట వకారం. అయింది, అవర్ణపూర్వమైంది. దీనికి యకారం అశ్వపరంగా ఉంది కాబట్టి ఇక్కడ కూడా యకారం లోపం వస్తుంది. అలాగే గవ్యూతి, గోయూతి, ఇక్కడ కూడా యకారం అశ్వపరంగా ఉంది. గోలో ఓకారానికి అవాదేశం వస్తుంది కాబట్టి దాంట్లో ఉన్న వకారం పదాంతమందున వకారమైంది. ఈ విధంగా ఇక్కడ ఈ గవ్యం, నావ్యం, గవ్యూతి ఇట్లాంటి చోట ఈ వకారానికి లోపం వస్తోంది లోపశాకల్యశ అనే సూత్రం చేత. దీన్ని నివారించాలి. ఎందుకంటే యకారంలో అక్కడ వకార లోపం వచ్చేస్తే గవ్యం రూపం సిద్ధించదు, నావ్యం రూపం సిద్ధించదు. ఎప్పుడు కూడా వ్యాకరణము ప్రయోగంలో ఉన్న రూపాలకి, ఆ శబ్దజాలానికి, ఆ పదజాలానికి సంస్కారం కలగజేస్తుంది. అంతేగాని ప్రయోగంలో ఉన్నది తప్పు, మేము కొత్తగా చెబుతున్నాం ఇలా వాడండి అని వ్యాకరణం చెప్పదు ఎప్పుడు. అంచేత ప్రయోగ శరణం వ్యాకరణం అని అన్నారు. అంటే ప్రయోగాన్ని బట్టి వ్యాకరణ సూత్రాలు ఉంటాయి కానీ వ్యాకరణ సూత్రాలను బట్టి ప్రయోగాలు రావు. మనం నేర్చుకునేటప్పుడు ప్రస్తుతః సంధులన్నీ జరిగిపోయినటువంటి భాష ముందుంటుంది. ఆ భాషను పరిశీలించి ఎక్కడ ఎటువంటి మార్పులు వస్తున్నాయో వాటిని సూత్రీకరణ చేయడం మాత్రమే వ్యాకరణం చేస్తుంది. అంచేత ఈ గవ్యము, నావ్యము అనే ప్రయోగాల్లో ఉన్నాయి. వాటిని ఇప్పుడు తప్పడానికి లేదు. వాటిని ఏదో విధంగా సాధించాలి. ఎలా సాధించాలి? ఇక్కడేమో లోపశాకల్యశ అనే సూత్రం చేత ఈ వకారాన్ని లోపం వస్తుంది. ఆ లోపం రాకుండా చేయాలి. అందుకోసం ఏం చెప్పారు? వాంతః అనే చోట వకారానికి ముందు ఇంకొక వకారం పెట్టుకోండి అన్నారు, వాంతః అని. అలాగే గోర్యూతో ఛందస్సు ఉపసంఖ్యానం అని సూత్రం ఉంది, అక్కడ ఆ ఛందస్సుకి ముందు ఒక వకారం పెట్టుకోండి అన్నారు. ఏమిటి వకారం పెడితే ఉపయోగం ఏమిటంటే వాంతః అంటే వకారాంతము, ఉవ్వు అని చెప్పడం వల్ల వాంతః వాంతః అనుకోండి, అంటే వకారం అంతమందున్నది అంటే అవ్వనేటువంటి ఆదేశము, ఆవ్వనే ఆదేశము వకారం అంతమందున్నటువంటి ఆదేశాలే, అంటే అవి వకారాంతంగానే ఉంటాయి. రెండోసారి చెప్పడం వల్ల వాంత ఆదేశము వాంతాదేశంగానే ఇక్కడ ఉంటుంది అని చెప్పారు. అలా వాంతాదేశంగానే ఉండడము అని చెప్పడం వల్ల ఏమవుతుంది, వకారము వినపడాలి, ప్రయోగంలో వినపడుతోంది కాబట్టి వకారము లోపించదు అని తాత్పర్యం అన్నమాట. వకారో నలుప్యత ఇతి యావతు. ఆ విధంగా అక్కడ వకార లోపము రాకుండగా నివారించారు. అయితే ఇది అన్ని చోట్ల కుదరదు, అందుకోసమే ఇక్కడే చెప్పారు. వాంతో ఈ ప్రత్యయే అనే సూత్రంలోను, గోర్యూతో ఛందస్సి ఉపసంఖ్యానం అనే వార్తికంలోను ఈ రెండు చోట్లే ఈ వాంతాదేశము వాంతాదేశంగానే ఉంటుంది, వకారము లోపించదు అని చెప్పారన్నమాట. ఎందుకంటే ఇతరత్రా మళ్ళీ లోపాలు వచ్చేటువంటి ప్రయోగాలు ఉంటాయి, అందుచేత అన్ని చోట్ల వాంతాదేశం వస్తే వకారం లోపించదు అని అనుకోకూడదు. అది సరే, ఇక్కడితో ఆపేద్దాము. ఎవరికైనా సందేహాలు ఉన్నాయా? మీరంతా బుద్ధిమంతులు.